திருச்சிற்றம்பலம். தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஸ்ரீஹாலாஸ்ய மகாத்மியம் 27வது அத்தியாயம். இந்த அத்தியாயத்தில் கல்யாணிக்கு கரும்பு கொடுக்கறத பற்றி பார்க்க போகிறோம். சப்தவிம்சோऽध्यायः. ऋषयः. कुम्भसम्भव सर्वज्ञ तव वागमृतं वयं पीत्वा श्रवणपात्रैश्च तृप्तिं च न लभामहे. किं चकार पुनःसिद्धः किं चकार स पाण्ड्यराट् इति सर्वं समाश्रक्ष्व श्रोतुं कौतूहलं हिनः. तेषां वाक्यं समाकर्ण्य भगवान् कुम्भसम्भवः वक्तुमारपदाशेषं चरित्रं नृपसिद्धयोः. अगस्त्यः शृणुध्वमत विप्रेन्द्रो लीलां हालास्यवासिनः. इक्षुदण्डप्रदानाख्यं शिलामयगजाय च अताभिषेकपाण्ड्यस्तु प्रेषयामास मन्त्रिणः. कर्तुं चिद्दस्य चाह्वानं समर्थान् सर्वकर्मसु. ते गत्वा प्रार्थयमासुर् अन्तिकं सिद्धरूपिणः. स्वामिन् सिद्धसमगच्छ महाराजस्य मन्दिरम्. सर्वानुग्रहकृत्वं हि कुरु तस्याप्यनुग्रहम्. सिद्धश्रुत्वा वचस्तेषां प्राह प्रहसिताननः. अभिषेकतरपाण्ड्यस्य महाराजशेखरः. अहं सिद्धस्तपस्वी च किं कार्यं मम तेन वै इत्युक्त्वा प्रेषिताः सर्वे सचिवाः पाण्ड्यभूपतेः. श्रुत्वाभिषेकपाण्ड्योऽपि सिद्धस्य वचनं च तैः. गर्वेण महता युक्तस्तेन किं वा भविष्यति इति मत्वा च मनसि तूष्णीमास्ते स्म भूपतिः. एकदा सुन्दरेशस्य शम्भोरायतनाश्रितं वायव्यं दिग्गजं पश्यन् स सिद्धः समवस्थितः. तथा मकरसङ्क्रान्ति पुण्यकालः समागतः. हेमपद्माकरे स्नात्वा महान् पाण्ड्यमहीपतिः नन्तुमेषं कृदोद्योगेश. तदानीं सहसाभ्यगात् पुरोगता कञ्चुकिनो महाकाया महाबलाः. मदोत्तदाभूषिताश्च पाण्ड्यपार्थिवकिङ्कराः. सिद्धं प्रहर्तुम् उद्युक्ता हेमवेत्रलसत्कराः. उत्तिष्ठोत्तिष्ठ हे सिद्ध दुर्बुद्धे गच्छ सत्वरं. देवं वन्दितुमायाति प्रदक्षिणवशास्त्रपः. मुहुर्मुहुरिति प्रोच्चैः प्राहुस्ते सोऽपि निर्भयः. न चचालस किञ्चिन्न भवन्त दृढमासनम्. ततः पाण्ड्यमहिबालस सिद्धस्यान्तिकमाययौ. निश्चलं चित्रगमिव सिद्धवेषधरं हरं. विलोक्य विस्मितो भूत्वा सस्मितं पृच्छसि स्म सः. भवान् ककुत आयात किमर्थमिह वर्तते. का विद्या तव का शक्तिः का संज्ञा कथयाद्यनः इति राजवच श्रुत्वा सिद्धो वक्तुं प्रचक्रमे. सिद्धः राजन् पाण्ड्यकुलोत्तुङ्ग सर्वं तत् श्रोतुमर्हसि. अहं सिद्धो ह्यनाथस्तु भिक्षाशी स्वैरसञ्चरः. मम देशस्तु काश्मीरः पुरी वाराणसी प्रभो. तत्प्रेदशाद्विनिर्गत्य शिवक्षेत्राणि दर्शयन् क्रमादिगतिपयैर्मासैर् आगतोऽस्मि शनैः शनैः. अनादिभूतमखिल जगत्कारणमव्ययम्. श्रीमद्हालास्य नाथाख्यं मूललिङ्गं च दर्शितुं
मनुजानां च सर्वेषां मधुरापुरवासिनां विविधान् मत्प्रभावांश प्रदर्शयितुमद्भुतान् प्रदातुं वाञ्छितार्थांश वर्ते अस्यां पुरी भूपते। नास्ति विद्यासु सर्वासु लोकेष्विदिता मया मयि सन्ति महीपाल सदा सर्वाश शक्तयः आज्ञासिद्धश्च नाम्नाहं किं कार्यं ते महाप्रभो इत्युक्त्वा स्मितवक्त्रः सन्यथा पूर्वं सुखं स्थितः नैरपेक्ष्यं च दर्पं च दृष्ट्वा धैर्यं च भूपतिः दूष्णिमदिष्टत्रैः किं कर्तव्यमिति स्मरन् तदा कृषिवलः कश्चित् राजानं द्रष्टुमागतः इक्षुदण्डमधिस्थूलम् अतिदीर्घं सुकोमलं विशालपर्वसंयुक्तं नयनन्दनदायकं प्रायच्छत्स महीपालो हस्तेनापि तमगृहीतो अपूर्वमिक्षुकाण्डं च विलोक्य प्रीतिमानसः पुनः प्रागसतं सिद्धं शिलानिश्चलविग्रहम् आज्ञासिद्धो भवान् सिद्ध सत्यं चेन्मम हस्तकम् इक्षुकाण्डं पक्षयतु विमानादरिगजः शिलामयगजस्तं तु भक्षयिष्यति चेत्ततः सर्वं ददामि स्वेष्टं भो मन्नादश्य भविष्यसि तच्छ्रुत्वा सहसा सिद्धो नृपतेर्वाक्यविस्तरं स्मयमानमुखाम्भोज इदं वचनम् अब्रवीतो राजन् शशिकुलाधीश शासितारातिमण्डल तव सर्वं ददामीति निरर्थकवचो अब्रवीः एकानवद्या विद्या चेद्यस्मिन् स पुरुषोत्तमः सर्वलोकाधिपूज्यश्च सर्वविद्याधिकस्त्वहम् अर्थोऽभिलषितः सर्वै मय्यस्ति हि महीपते किञ्चिन्नास्ति महीपाला मया त्वथोऽभिकाङ्क्षितं पश्य पश्य नृपेत्युक्त्वा गजस्याज्ञां ददौ दृशा भूपतेर्भुजगं सद्य इक्षुकाण्डं मनोहरम् आदाय चरमादङ्ग सुन्दराज्ञा तवास्त्विति श्रुत्वा आज्ञावचनं तस्य महसिद्धस्य चाद्भुतं युगान्तमेघसदृशम् अहाप्रुंस्हितसंयुतः बिभस्तु भूपहस्तातम् आदाय भक्षयध्यक्षणात् महार्काञ्च महदीप्तां मानिताञ्च महीपतेः मृणालशङ्कया तास्य जग्राहैकावलीमपि तामधातुं समुद्युक्ता हाहेति निकटस्थिताः गजत्वं भक्षयेत्युक्त्वा सिद्धज्ञां ददौ कृदा तदा गम्भीरपीत्कारं कुर्वस्तां स मदङ्गजः भक्षयामास सिद्धस्य तस्य वाक्याभिचोदितः नृपो विषादिगृत्सन् रुक्षं सिद्धमलोकयत् प्रहर्तुं कृतसन्नाः योधसिद्धान्तिकं गताः सहसोत्थाय सिद्धस्य तान् विलोक्य बहून् पदान् अभयीकृतहस्तः सन् स्तम्भयित्वा स्वशक्तितः दिष्टदिष्टेति पर्यैतान् हसंस्तत्रैव तस्तिवान् त्यक्त्वा रोषं विस्मितः सन्विलोक्यास्य च वैभवम् सचिवै संवृतस्मारात् सिद्धपादाम्बुजद्वयम् स्वोत्तमाङ्गं समारोप्य पुलकाञ्चितविग्रहः अपराधं क्षमस्वेति पुनः पुनरुदीरयन् परं परवशो भूत्वा तस्थौ स्तम्भ इवाचलः अथ सिद्धः समालोक्य भक्त्या भीत्या च संयुतं वाञ्छितार्थं प्रार्थय त्वमिति प्राह महीपतिम् सिद्धवाक्यं समाकर्ण्य प्रणिपत्य कृताञ्जलिः
पुत्रं सद्गुणसंयुक्तं प्रार्थयामि प्रयच्छ भो। इति तत्प्रार्थनां श्रुत्वा सिद्धवेषधरो ब्रवीत् तवास्तु पुत्रसौभाग्यं महतैश्वर्यसंयुतं यशश्च दीर्घमायुष्य पश्चान्मुक्तिश्च शाश्वती। इत्युक्त्वा गजवक्त्रा च गृहीत्वैकावलीमपि तद्वा आशीर्भिश्च संवर्ध्य पाणिभ्यां पर्यमर्शयतो। इति पाण्ड्यमहीपालं परितोजवरार्पणात् सिद्धरूपी परशिवः सत्यानन्दचिदात्मकः। हालास्यनाथो भगवान् अन्तर्धानमगात्क्षणात् विचित्रं तच्चरित्रं च सिद्धस्यालोक्य भूपतिः निश्चित्य सुन्दरेशस्य विनोद इति मानसे लिङ्गमूर्तिधरस्यात् सुन्दरेशस्य सन्निधिं प्राप्य भक्त्या सम्प्रपन्यः कर्तुमारभत स्तुतिम्। अभिषेकपाण्ड्यकृता स्तुतिः। अभिषेकपाण्ड्यः परिपूर्णपरानन्द परचित्सद्यविग्रह सुन्दरेश्वर सर्वज्ञ त्राहि मामपराधिनम् पालाक्षिजातज्वलन लेलिहानमनोभव जीवन्मुक्तिपुरीनाथ त्राहि मामपराधिनम् पारिजातगुणाधीत पादपङ्कजवैभव कदम्बगानाध्यक्ष त्राहि मामपराधिनम् भक्तप्रार्थितसर्वार्थ कामधेनो पुरान्तक करुणावरुणावास त्राहि मामपराधिनम् कैवल्यदाननिरत कालकूटभयापः कन्यकानगरीनाथ त्राहि मामपराधिनम् कमलापतिवागीशस श्रीशभ्रमुखामरैः परिपूजितपादाब्ज त्राहि मामपराधिनम् पञ्चास्य पन्नगाङ्काङ्ग परानन्दप्रदायक पर्वदाधीशजामातः त्राहि मामपराधिनम् परात्परपदाम्बोज परित्यानरदात्मना काङ्क्षितार्थप्रत स्वामिन् त्राहि मामपराधिनम् अपराधाष्टकं स्तोत्रं यः पठेत् तव सन्निधौ तस्यानन्दापराधं च क्षमस्व करुणानिधे। इति श्रुत्वा महालिङ्गं प्रणिपत्य मुहुर्मुहुः पुनरप्यार्यया भूपस्तुष्टाव परमेश्वरम् हालास्यनादशम्भो परिहृत भक्तभारत एव त्वम् अहमपि तव पादाम्बुज शरणस्त्वं पाहि मां महेशान कदम्बकान्तकान्तार किल्पितेन्द्रविमानग शम्भो क्षमस्वापरदान् कृतानज्ञानतप्रभो। इत्यादिभिश्च स्तुत्वा विस्मिता मानसः पुनः पुनः प्रणम्यात नृपास्वालयमाययौ अथ विक्रमपाण्डाख्यं पुत्रं लब्ध्वा महोजसं तस्मिन् निक्षिप्य भूपारम् अभिषेकधरो नृपः श्रीमद्हालास्यनाथस्य कृपाप्राप्तमनोरथः भुवि भुक्त्वा चिरं भोगान्ते कैवल्यमाप्तवान् अथ विक्रमपाण्ड्योऽपि पितुरभ्यधिकां श्रियं लब्ध्वा सुन्दरनाथस्य महेशस्य कृपाबलात् विद्याविनयसौभाग्य सर्वसम्पत्समन्वितः राज्यं चकारनीत्या च सर्वलोकाभिनन्दितः यस्यान्यायेषु काण्डं च जग्राह ग्रावकुञ्जरः
उद्दण्डशुण्डादण्डस्सन्नमस्तस्मै पिनाकिने इति हालास्यनाथस्य सिद्धवेषधरस्य च लीलाश्रवणमात्रेण नरपापैर्विमुच्यते इत्येकविंशां लीलां यः शृणोति मनुजः स तु लब्ध्वा समस्ताः सिद्धिश्च भुक्त्वा भोगानि होतमान् ज्ञानोढुपेन सन्त्रिय दुस्तरं भवसागरं श्रीमद्हालास्यनाथस्य सायुज्यं लभते ध्रुवम्। इति श्रीस्कान्दे महापुराणे अगस्त्यसंहितायां हालास्यमाहात्म्ये शिलागजेक्षुकाण्डप्रदानं नाम सप्तविंशोऽध्यायः। नमः पार्वतीपतये हर हर महादेवा। தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஓம் நம சிவாய. திருச்சிற்றம்பலம்.